श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद। श्रीं ह्रीं श्रीं ॐ महालक्ष्मी नमः। नमः कमलवासिन्ये नारायण्ये नमो नमः। कृष्णप्रियाये साराये पद्माये च नमो नमः। श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद। श्रीं ह्रीं श्रीं ॐ महालक्ष्मी नमः। पद्मपत्रेक्षयाये च पद्मास्याये नमो नमः। पद्मासनाये पद्मिन्ये वैष्णव्ये च नमो नमः। श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद। श्रीं ह्रीं श्रीं ॐ महालक्ष्मी नमः। सर्वसंपत्स्वरूपाये सर्वद्राक्षये नमो नमः। सुखदाये मोक्षदाये सिद्धिदाये नमो नमः। श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद। श्रीं ह्रीं श्रीं ॐ महालक्ष्मी नमः। हरि भक्ति प्रदात्रे च हर्षदात्रे नमो नमः। कृष्ण वक्षस्थिताये कृष्णाशये नमो नमः। श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद। श्रीं ह्रीं श्रीं ॐ महालक्ष्मी नमः। कृष्णशोभास्वरूपाये रत्नपद्मे च शोभने सम्पद्धिष्ठातृदेव्ये च महादेव्यै नमो नमः। श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद। श्रीं ह्रीं श्रीं ॐ महालक्ष्मी नमः। शस्याधिष्ठातृदेव्ये च शस्यायै च नमो नमः। नमो बुद्धिस्वरूपाये बुद्धिदाये नमो नमः। श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद। श्रीं ह्रीं श्रीं महालक्ष्मी नमः। वैकुण्ठे च महालक्ष्मीर् लक्ष्मी क्षीरोदसागरे स्वर्गलक्ष्मी दृङ्गृहे च राजलक्ष्मीर्नृपालये। श्रीं ह्रीं ह्रीं कमले कमलालये प्रसीद प्रसीद। श्रीं ह्रीं ह्रीं ॐ महालक्ष्मी नमः। गृहलक्ष्मीश्च गृहाणां गेहे च गृहदेवता सुरभिसां गवा माता दक्षिणायज्ञकामिनी। श्रीं ह्रीं ह्रीं कमले कमलालये प्रसीद प्रसीद। श्रीं ह्रीं ह्रीं महालक्ष्मी नमो नमः। अदितिर्देव माता त्वं कमला कमलालये स्वाहा तं च वीरदाने काव्यदाने स्वधा स्मृता। श्रीं ह्रीं ह्रीं कमले कमलालये प्रसीद प्रसीद। श्रीं ह्रीं ह्रीं महालक्ष्मी नमो नमः। तवं हि विष्णुस्वरूपा च सर्वधारा वसुन्धरा शुद्धस्वरूपा स्वरूपा त्वं नारायणपरायणा। श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद। श्रीं ह्रीं ह्रीं महालक्ष्मी नमो नमः। क्रोधहिंसा वर्जिता च वरदा च शुभानना परमार्थप्रदात्वं च हरिदास्यप्रदा परा। श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद। श्रीं ह्रीं श्रीं महालक्ष्मी नमो नमः। यथा विना जगत् सर्वं भस्मी भूतामसारकं जन्मृत्युं च विश्वं च शिवतुल्यं यथा विना। श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद। श्रीं ह्रीं श्रीं महालक्ष्मी नमो नमः। सर्वेषां च परात्वं हि सर्वबान्धवजुरूपिणी यथा विना च सभ्याश्चो बान्धर्वे बान्धवः सदा। श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद। श्रीं ह्रीं श्रीं महालक्ष्मी नमो नमः। त्वया हीनो बन्धुहीना त्वया युक्ता सबान्धवाः धर्मार्थकाममोक्षाणां त्वं च कारणरूपिणी। श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद। श्रीं ह्रीं श्रीं महालक्ष्मी नमो नमः। यथा माता स्तनन्तानां शिशूनां शैव शवे सदा तथा त्वं सर्वदा माता सर्वेषां सर्वरूपतः। श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद। श्रीं ह्रीं श्रीं
महालक्ष्मी नमो नमः। मातृहीनस्तन त्यक्त्याज दैवज्जीवति देवतः त्वया हीनो न कोपीज जित्ते वेच निश्चितम्। श्रीं ह्रीं ह्रीं कमले कमलालये प्रसीद प्रसीद। श्रीं ह्रीं श्रीं महालक्ष्मी नमो नमः। सुप्रसन्ना स्वरूपात्वं मां प्रसन्ना भवाम्बिके। वैरग्रस्तं च विषयं देहि मह्यं सनातनी। श्रीं ह्रीं ह्रीं कमले कमलालये प्रसीद प्रसीद। श्रीं ह्रीं ह्रीं महालक्ष्मी नमो नमः। वयं यावत्त्वजाहीना बन्धुहीनाश्च भिक्षुकाः सर्वसम्पद्विनिनांश्च ताद्देवहरिप्रिये। श्रीं ह्रीं ह्लीं कमले कमलालये प्रसीद प्रसीद। श्रीं ह्रीं ह्रीं महालक्ष्मी नमो नमः। राज्यं देहि श्रियं देहि बलं देहि सुरेश्वरी। कीर्तिं देहि धनं देहि यशो मह्यं च देवहि। श्रीं ह्रीं ह्रीं कमले कमलालये प्रसीद प्रसीद। श्रीं ह्रीं ह्रीं महालक्ष्मी नमो नमः। कामं देहि मतिं देहि भोगां देहि हरिप्रिये। ज्ञानं देहि च धर्मं च सर्वसौभाग्यमेक्षदम्। श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद। श्रीं ह्रीं श्रीं महालक्ष्मी नमो नमः। प्रभावं च प्रतापं च सर्वाधिकारमेव च जय पराक्रमं च युद्धे परमेश्वर्यजमेव च। श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद। श्रीं ह्रीं श्रीं महालक्ष्मी नमो नमः। इदं स्तोत्रं महापुण्यं त्रिसंध्यञ्च पठेन्नरः कुबेरतुल्य भवेत् राजराजेश्वरो महान्। श्रीं ह्रीं ह्रीं कमले कमलालये प्रसीद प्रसीद। श्रीं ह्रीं श्रीं महालक्ष्मी नमो नमः। सिद्धिस्तोत्रं यदि पठेत् सोऽपि कल्पतरुन्नरः पञ्चलक्षे जपेनैव स्तोत्रसिद्धिर्भवेन्द्रुणां। श्रीं ह्रीं ह्रीं कमले कमलालये प्रसीद प्रसीद। श्रीं ह्रीं ह्रीं महालक्ष्मी नमो नमः। सिद्धिस्तोत्रं यथे पठेत् मासे कंच संयतः महासुखी च राजेन्द्रो भविष्यति न संशयः। श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद। श्रीं ह्रीं श्रीं महालक्ष्मी नमो नमः। ॐ नमः इति। श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद। श्रीं ह्रीं श्रीं ॐ महालक्ष्मी नमः। नमः कमलवासिन्ये नारायण्ये नमो नमः। कृष्णप्रियाये साराये पद्माये च नमो नमः। श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद। श्रीं ह्रीं श्रीं ॐ महालक्ष्मी नमः। पद्मपत्रे क्षयाये च पद्मास्याये नमो नमः। पद्मासनाये पद्मिन्ये वैष्णव्ये च नमो नमः। श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद। श्रीं ह्रीं श्रीं ॐ महालक्ष्मी नमः। सर्वसम्पत्स्वरूपाये सर्वद्राक्षे नमो नमः। सुखदाये मोक्षदाये सिद्धिदाये नमो नमः। श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद। श्रीं ह्रीं श्रीं ॐ महालक्ष्मी नमः। हरिभक्ते प्रदात्रे च हर्षदात्रे नमो नमः। कृष्णवक्षस्थिताये कृष्णाशये नमो नमः। श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद। श्रीं ह्रीं श्रीं ॐ महालक्ष्मी नमः। कृष्णशोभास्वरूपाये रत्नपद्मे च शोभने सम्पद्धिष्ठातृदेव्ये च महादेव्यै नमो नमः। श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद। श्रीं ह्रीं श्रीं ॐ महालक्ष्मी नमः।
शस्याधिष्ठातृदेव्ये च शस्यायै च नमो नमः। नमो बुद्धिस्वरूपायै बुद्धिदायै नमो नमः। श्रीं ह्रीं ह्रीं कमले कमलालये प्रसीद प्रसीद। श्रीं ह्रीं ह्रीं महालक्ष्म्यै नमः। वैकुण्ठे च महालक्ष्मीर्लक्ष्मी क्षीरोदसागरे स्वर्गलक्ष्मी दृङ्गृहे च राजलक्ष्मीर्नृपालये। श्रीं ह्रीं ह्रीं कमले कमलालये प्रसीद प्रसीद। श्रीं ह्रीं ह्रीं ॐ महालक्ष्म्यै नमः। गृहलक्ष्मीश्च गृहाणां गेहे च गृहदेवता सुरभिसां गवा माता दक्षिणायज्ञकामिनी। श्रीं ह्रीं ह्रीं कमले कमलालये प्रसीद प्रसीद। श्रीं ह्रीं ह्रीं महालक्ष्म्यै नमो नमः। अदितिर्देव माता त्वं कमला कमलालये स्वाहा तं च वीरदाने काव्यदाने स्वधा स्मृता। श्रीं ह्रीं ह्रीं कमले कमलालये प्रसीद प्रसीद। श्रीं ह्रीं ह्रीं महालक्ष्म्यै नमो नमः। तवं हि विष्णुस्वरूपा च सर्वधारा वसुन्धरा शुद्धस्वरूपा स्वरूपा त्वं नारायणपरायणा। श्रीं ह्रीं ह्रीं कमले कमलालये प्रसीद प्रसीद। श्रीं ह्रीं ह्रीं महालक्ष्म्यै नमो नमः। क्रोधहिंसा वर्जिता च वरदा च शुभानना परमार्थप्रदा त्वं च हरिदास्यप्रदा परा। श्रीं ह्रीं ह्रीं कमले कमलालये प्रसीद प्रसीद। श्रीं ह्रीं ह्रीं महालक्ष्म्यै नमो नमः। यथा विना जगत्सर्वं भस्मी भूतामसारकं जन्मृत्युं च विश्वं च शिवतुल्यं यथा विना। श्रीं ह्रीं ह्रीं कमले कमलालये प्रसीद प्रसीद। श्रीं ह्रीं ह्रीं महालक्ष्म्यै नमो नमः। सर्वेषां च परात्वं हि सर्वबान्धवजुरूपिणी यथा विना च सभ्याश्चो बान्धर्वे बान्धवः सदा। श्रीं ह्रीं ह्रीं कमले कमलालये प्रसीद प्रसीद। श्रीं ह्रीं ह्रीं महालक्ष्म्यै नमो नमः। त्वया हीनो बन्धुहीना त्वया युक्ता सबान्धवाः धर्मार्थकाममोक्षाणां त्वं च कारणरूपिणी। श्रीं ह्रीं ह्रीं कमले कमलालये प्रसीद प्रसीद। श्रीं ह्रीं ह्रीं महालक्ष्म्यै नमो नमः। यथा माता स्तनन्तानां शिशूनां शैव शवे सदा तथा त्वं सर्वदा माता सर्वेषां सर्वरूपतः। श्रीं ह्रीं ह्रीं कमले कमलालये प्रसीद प्रसीद। श्रीं ह्रीं ह्रीं महालक्ष्म्यै नमो नमः। मातृहीनस्तनत्यक्त्याज दैवज्जीवति देवतः त्वया हीनो न कोऽपी च जित्ते वेच निश्चितम्। श्रीं ह्रीं ह्रीं कमले कमलालये प्रसीद प्रसीद। श्रीं ह्रीं ह्रीं महालक्ष्म्यै नमो नमः। सुप्रसन्ना स्वरूपा त्वं मां प्रसन्ना भवाम्बिके। वैरग्रस्तं च विषयं देहि मह्यं सनातनी। श्रीं ह्रीं ह्रीं कमले कमलालये प्रसीद प्रसीद। श्रीं ह्रीं ह्रीं महालक्ष्म्यै नमो नमः। वयं यावत्त्वया हीना बन्धुहीनाश्च भिक्षुकाः सर्वसम्पद्विनांश्च तद्देव हरिप्रिये। श्रीं ह्रीं ह्लीं कमले कमलालये प्रसीद प्रसीद। श्रीं ह्रीं ह्रीं महालक्ष्म्यै नमो नमः। राज्यं देहि श्रियं देहि बलं देहि सुरेश्वरि कीर्तिं देहि धनं देहि यशो मह्यं च देवहि। श्रीं ह्रीं ह्रीं कमले कमलालये प्रसीद प्रसीद। श्रीं ह्रीं ह्रीं महालक्ष्म्यै नमो नमः। कामं देहि मतिं देहि भोगां देहि हरिप्रिये ज्ञानं देहि च धर्मं च सर्वशोभामेक्षदम्। श्रीं ह्रीं ह्रीं कमले कमलालये प्रसीद प्रसीद। श्रीं ह्रीं ह्रीं महालक्ष्म्यै नमो नमः। प्रभावं च प्रतापं च सर्वाधिकारमेव च जयपराक्रमं च युद्धे परमेश्वर्ययमेव च। श्रीं ह्रीं ह्रीं कमले कमलालये प्रसीद प्रसीद। श्रीं ह्रीं ह्रीं महालक्ष्म्यै नमो नमः। इदं स्तोत्रं महापुण्यं त्रिसंध्यं पठेन्नरः
कुबेर तुल्य भवेत् राजराजेश्वरो महान। श्रीं ह्रीं ह्रीं कमले कमलालये प्रसीद प्रसीद। श्रीं ह्रीं ह्रीं महालक्ष्मी नमो नमः। सिद्धिस्तोत्रं यदि पठेत् सोपि कल्पतरुन्नरः। पञ्चलक्षे जपेनैव स्तोत्रसिद्धिर्भवेन्द्रुणां। श्रीं ह्रीं ह्रीं कमले कमलालये प्रसीद प्रसीद। श्रीं ह्रीं ह्रीं महालक्ष्मी नमो नमः। सिद्धिस्तोत्रं यदि पठेत् मासे कंच संयतः। महासुखी च राजेन्द्रो भविष्यति न संशयः। श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद। श्रीं ह्रीं श्रीं महालक्ष्मी नमो नमः। ॐ नमः इति। श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद। श्रीं ह्रीं श्रीं ॐ महालक्ष्मी नमः। नमः कमलवासिन्ये नारायण्ये नमो नमः। कृष्णप्रियाये साराये पद्माये च नमो नमः। श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद। श्रीं ह्रीं श्रीं ॐ महालक्ष्मी नमः। पद्मपत्रेक्षयाये च पद्मास्याये नमो नमः। पद्मासनाये पद्मिन्ये वैष्णव्ये च नमो नमः। श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद। श्रीं ह्रीं श्रीं ॐ महालक्ष्मी नमः। सर्वसम्पत्स्वरूपाये सर्वद्राक्षये नमो नमः। सुखदाये मोक्षदाये सिद्धिदाये नमो नमः। श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद। श्रीं ह्रीं श्रीं ॐ महालक्ष्मी नमः। हरिभक्ति प्रदात्रे च हर्षदात्रे नमो नमः। कृष्णवक्षस्थिताये कृष्णाशये नमो नमः। श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद। श्रीं ह्रीं श्रीं ॐ महालक्ष्मी नमः। कृष्णशोभास्वरूपाये रत्नपद्मे च शोभने सम्पद्धिष्ठातृदेव्ये च महादेव्यै नमो नमः। श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद। श्रीं ह्रीं श्रीं ॐ महालक्ष्मी नमः। शस्याधिष्ठातृदेव्ये च शस्यायै च नमो नमः। नमो बुद्धिस्वरूपाये बुद्धिदाये नमो नमः। श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद। श्रीं ह्रीं श्रीं महालक्ष्मी नमः। वैकुण्ठे च महालक्ष्मीर् लक्ष्मी क्षीरोदसागरे स्वर्गलक्ष्मी दृङ्गृहे च राजलक्ष्मीर्नृपालये। श्रीं ह्रीं ह्रीं कमले कमलालये प्रसीद प्रसीद। श्रीं ह्रीं ह्रीं ॐ महालक्ष्मी नमः। गृहलक्ष्मीश्च गृहाणां गेहे च गृहदेवता सुरभीसां गवा माता दक्षिणायज्ञकामिनी। श्रीं ह्रीं ह्रीं कमले कमलालये प्रसीद प्रसीद। श्रीं ह्रीं ह्रीं महालक्ष्मी नमो नमः। अदितिर्देव माता त्वं कमला कमलालये स्वाहा तं च वीरदाने काव्यदाने स्वधा स्मृता। श्रीं ह्रीं ह्रीं कमले कमलालये प्रसीद प्रसीद। श्रीं ह्रीं ह्रीं महालक्ष्मी नमो नमः। तवं हि विष्णुस्वरूपा च सर्वधारा वसुन्धरा शुद्धस्वरूपा स्वरूपा त्वं नारायणपरायणा। श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद। श्रीं ह्रीं ह्रीं महालक्ष्मी नमो नमः। क्रोधहिंसा वर्जिता च वरदा च शुभानना परमार्थप्रदात्वं च हरिदास्यप्रदा परा। श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद। श्रीं ह्रीं श्रीं महालक्ष्मी नमो नमः। यथा विना जगत्सर्वं भस्मी भूतामसारकं जन्मृत्युं च विश्वं च शिवतुल्यं यथा विना। श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद। श्रीं ह्रीं श्रीं महालक्ष्मी नमो नमः।
सर्वेषां च परात्वं हि सर्वबान्धवजुरूपिणी यथा विना च सभ्याश्च बान्धर्वे बान्धवः सदा। श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद। श्रीं ह्रीं श्रीं महालक्ष्मी नमो नमः। त्वया हीनो बन्धुहीना स्वया युक्ता सबान्धवाः धर्मार्थ काम मोक्षाणां त्वं च कारण रूपिणी। श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद। श्रीं ह्रीं श्रीं महालक्ष्मी नमो नमः। यथा माता स्तनन्तानां शिशूनां शैव शवे सदा तथा त्वं सर्वदा माता सर्वेषां सर्वरूपतः। श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद। श्रीं ह्रीं श्रीं महालक्ष्मी नमो नमः। मातृहीनस्तनत्यक्त्याज दैवज्जीवति देवतः त्वया हीनो नः कोऽपी च जित्ते वैच निश्चितम्। श्रीं ह्रीं ह्रीं कमले कमलालये प्रसीद प्रसीद। श्रीं ह्रीं श्रीं महालक्ष्मी नमो नमः। सुप्रसन्ना स्वरूपा त्वं मां प्रसन्ना भवाम्बिके। वैरग्रस्तं च विषयं देहि मह्यं सनातनी। श्रीं ह्रीं ह्रीं कमले कमलालये प्रसीद प्रसीद। श्रीं ह्रीं ह्रीं महालक्ष्मी नमो नमः। वयं यावत्त्वजाहीना बन्धुहीनाश्च भिक्षुकाः सर्वसम्पद्विनिनांश्च ताद्देवहरिप्रिये। श्रीं ह्रीं ह्लीं कमले कमलालये प्रसीद प्रसीद। श्रीं ह्रीं ह्रीं महालक्ष्मी नमो नमः। राज्यं देहि श्रियं देहि बलं देहि सुरेश्वरि कीर्तिं देहि धनं देहि यशो मह्यं च देवहि। श्रीं ह्रीं ह्रीं कमले कमलालये प्रसीद प्रसीद। श्रीं ह्रीं ह्रीं महालक्ष्मी नमो नमः। कामं देहि मतिं देहि भोगां देहि हरिप्रिये ज्ञानं देहि च धर्मं च सर्वसौभाग्यमेक्षदम्। श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद। श्रीं ह्रीं श्रीं महालक्ष्मी नमो नमः। प्रभावं च प्रतापं च सर्वाधिकारमेव च जयपराक्रमं च युद्धे परमेश्वर्ययमेव च। श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद। श्रीं ह्रीं श्रीं महालक्ष्मी नमो नमः। इदं स्तोत्रं महापुण्यं त्रिसंध्यञ्च पठेन्नरः कुबेरतुल्य भवेत् राजराजेश्वरो महान्। श्रीं ह्रीं ह्रीं कमले कमलालये प्रसीद प्रसीद। श्रीं ह्रीं श्रीं महालक्ष्मी नमो नमः। सिद्धिस्तोत्रं यदि पठेत् सोऽपि कल्पतरुन्नरः पञ्चलक्षे जपेनैव स्तोत्रसिद्धिर्भवेन्द्रुणां। श्रीं ह्रीं ह्रीं कमले कमलालये प्रसीद प्रसीद। श्रीं ह्रीं ह्रीं महालक्ष्मी नमो नमः। सिद्धिस्तोत्रं यथे पठेत् मासेकं च संयतः महासुखी च राजेन्द्रो भविष्यति न संशयः। श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद। श्रीं ह्रीं श्रीं महालक्ष्मी नमो नमः। ॐ नमः इति। श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद। श्रीं ह्रीं श्रीं ॐ महालक्ष्मी नमः। नमः कमलवासिन्ये नारायण्ये नमो नमः। कृष्णप्रियाये साराये पद्माये च नमो नमः। श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद। श्रीं ह्रीं श्रीं ॐ महालक्ष्मी नमः। पद्मपत्रेक्षयाये च पद्मास्याये नमो नमः। पद्मासनाये पद्मिन्ये वैष्णव्ये च नमो नमः। श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद। श्रीं ह्रीं श्रीं ॐ महालक्ष्मी नमः। सर्वसम्पत्स्वरूपाये सर्वद्राक्षये नमो नमः। सुखदाये मोक्षदाये सिद्धिदाये नमो नमः। श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद। श्रीं ह्रीं श्रीं ॐ महालक्ष्मी नमः। हरिभक्तिप्रदात्रे च हर्षदात्रे नमो नमः।
कृष्ण वक्ष स्थिताय कृष्णाशय नमो नमः। श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद। श्रीं ह्रीं श्रीं ॐ महालक्ष्मी नमः। कृष्ण शोभा स्वरूपाय रत्न पद्मे च शोभने संपद्धिष्ठातृदेव्ये च महादेव्यै नमो नमः। श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद। श्रीं ह्रीं श्रीं ॐ महालक्ष्मी नमः। शस्याधिष्ठातृदेव्ये च शस्यायै च नमो नमः। नमो बुद्धिस्वरूपाय बुद्धिदाय नमो नमः। श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद। श्रीं ह्रीं श्रीं महालक्ष्मी नमः। वैकुंठे च महालक्ष्मीर् लक्ष्मी क्षीरोदसागरे स्वर्गलक्ष्मी दृङ्गृहे च राजलक्ष्मीर्नृपालये। श्रीं ह्रीं ह्रीं कमले कमलालये प्रसीद प्रसीद। श्रीं ह्रीं ह्रीं ॐ महालक्ष्मी नमः। गृहलक्ष्मीश्च गृहाणां गेहे च गृहदेवता सुरभीसां गवां माता दक्षिणायज्ञकामिनी। श्रीं ह्रीं ह्रीं कमले कमलालये प्रसीद प्रसीद। श्रीं ह्रीं ह्रीं महालक्ष्मी नमो नमः। अदितिर्देव माता त्वं कमला कमलालये स्वाहा तं च वीरदाने काव्यदाने स्वधा स्मृता। श्रीं ह्रीं ह्रीं कमले कमलालये प्रसीद प्रसीद। श्रीं ह्रीं ह्रीं महालक्ष्मी नमो नमः। तवं हि विष्णुस्वरूपा च सर्वधारा वसुन्धरा शुद्धस्वरूपा स्वरूपा त्वं नारायणपरायणा। श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद। श्रीं ह्रीं ह्रीं महालक्ष्मी नमो नमः। क्रोधहिंसा वर्जिता च वरदा च शुभानना परमार्थप्रदात्वं च हरिदास्यप्रदा परा। श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद। श्रीं ह्रीं श्रीं महालक्ष्मी नमो नमः। यथा विना जगत्सर्वं भस्मी भूतामसारकं जन्मृत्युं च विश्वं च शिवतुल्यं यथा विना। श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद। श्रीं ह्रीं श्रीं महालक्ष्मी नमो नमः। सर्वेषां च परात्वं हि सर्वबान्धवजुरूपिणी यथा विना च सभ्याश्चो बान्धर्वे बान्धवः सदा। श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद। श्रीं ह्रीं श्रीं महालक्ष्मी नमो नमः। त्वया हीनो बन्धुहीना स्वया युक्ता सबान्धवाः धर्मार्थकाममोक्षाणां त्वं च कारणरूपिणी। श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद। श्रीं ह्रीं श्रीं महालक्ष्मी नमो नमः। यथा माता स्तनन्तानां शिशूनां शैव शवे सदा तथा त्वं सर्वदा माता सर्वेषां सर्वरूपतः। श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद। श्रीं ह्रीं श्रीं महालक्ष्मी नमो नमः। मातृहीनस्तनत्यक्त्याज दैवज्जीवति देवतः त्वया हीनो न कोऽपि च जित्ते वैच निश्चितम्। श्रीं ह्रीं ह्रीं कमले कमलालये प्रसीद प्रसीद। श्रीं ह्रीं श्रीं महालक्ष्मी नमो नमः। सुप्रसन्ना स्वरूपा त्वं मां प्रसन्ना भवाम्बिके वैरग्रस्तं च विषयं देहि मह्यं सनातनी। श्रीं ह्रीं ह्रीं कमले कमलालये प्रसीद प्रसीद। श्रीं ह्रीं ह्रीं महालक्ष्मी नमो नमः। वयं यावत्त्वयाहीना बन्धुहीनाश्च भिक्षुकाः सर्वसम्पद्विनाश्च ताद्देव हरिप्रिये। श्रीं ह्रीं ह्लीं कमले कमलालये प्रसीद प्रसीद। श्रीं ह्रीं ह्रीं महालक्ष्मी नमो नमः। राज्यं देहे श्रियं देहे बलं देहे सुरेश्वरे कीर्तिं देहे धनं देहे यशो मह्यं च देवहि। श्रीं ह्रीं ह्रीं कमले कमलालये प्रसीद प्रसीद। श्रीं ह्रीं ह्रीं महालक्ष्मी नमो नमः। कामं देहे मतिं देहे भोगां देहे हरिप्रिये
ज्ञानं देहि च धर्मं च सर्वशोभामेक्षदं श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं महालक्ष्मी नमो नमः प्रभावं च प्रतापं च सर्वाधिकारमेव च जय पराक्रमं च युद्धे परमेश्वर्यजमेव च श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं महालक्ष्मी नमो नमः इदं स्तोत्रं महापुण्यं त्रिसंध्यञ्च पठेन्नरः कुबेरतुल्य भवेत् राजराजेश्वरो महान् श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं महालक्ष्मी नमो नमः सिद्धिस्तोत्रं यदि पठेत् सोपि कल्पतरुन्नरः पञ्चलक्षे जपेनैव स्तोत्रसिद्धिर्भवेन्द्रुणां श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं महालक्ष्मी नमो नमः सिद्धिस्तोत्रं यथे पठेत् मासेकं च संयतः महासुखी च राजेन्द्रो भविष्यति न संशयः श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं महालक्ष्मी नमो नमः ॐ नमः इति श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ॐ महालक्ष्मी नमः नमः कमलवासिन्ये नारायण्ये नमो नमः कृष्णप्रियाये साराये पद्माये च नमो नमः श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ॐ महालक्ष्मी नमः पद्मपत्रेक्षयाये च पद्मास्याये नमो नमः पद्मासनाये पद्मिन्ये वैष्णव्ये च नमो नमः श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ॐ महालक्ष्मी नमः सर्वसंपत्स्वरूपाये सर्वद्राक्षये नमो नमः सुखदाये मोक्षदाये सिद्धिदाये नमो नमः श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ॐ महालक्ष्मी नमः हरिभक्ते प्रदात्रे च हर्षदात्रे नमो नमः कृष्णवक्षस्थिताये कृष्णाशये नमो नमः श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ॐ महालक्ष्मी नमः कृष्णशोभास्वरूपाये रत्नपद्मे च शोभने सम्पद्धिष्ठातृदेव्ये च महादेव्यै नमो नमः श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ॐ महालक्ष्मी नमः शस्याधिष्ठातृदेव्ये च शस्यायै च नमो नमः नमो बुद्धिस्वरूपाये बुद्धिदाये नमो नमः श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं महालक्ष्मी नमः वैकुण्ठे च महालक्ष्मीर्लक्ष्मी क्षीरोदसागरे स्वर्गलक्ष्मी दृङ्गृहे च राजलक्ष्मीर्नृपालये श्रीं ह्रीं ह्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं ह्रीं ॐ महालक्ष्मी नमः गृहलक्ष्मीश्च गृहाणां गेहे च गृहदेवता सुरभिसां गवां माता दक्षिणायज्ञकामिनी श्रीं ह्रीं ह्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं ह्रीं महालक्ष्मी नमो नमः अदितिर्देव माता त्वं कमला कमलालये स्वाहा तं च विरदाने काव्यदाने स्वधा स्मृता श्रीं ह्रीं ह्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं ह्रीं महालक्ष्मी नमो नमः तवं हि विष्णुस्वरूपा च सर्वधारा वसुन्धरा शुद्धस्वरूपा स्वरूपा त्वं नारायणपरायणा श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं ह्रीं महालक्ष्मी नमो नमः क्रोधहिंसावर्जिता च वरदा च शुभानना
परमार्थ प्रदात्मं च हरिदास्य प्रदापरा श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं महालक्ष्मी नमो नमः। यथा विना जगत् सर्वं भस्मी भूतामसारकं जन्मृत्युं च विश्वं च शिवतुल्यं यथा विना श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं महालक्ष्मी नमो नमः। सर्वेषां च परात्वं हि सर्वबान्धवजुरूपिणी यथा विना च सभ्याश्चो बान्धर्वे बान्धवः सदा श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं महालक्ष्मी नमो नमः। त्वया हीनो बन्धुहीना स्वया युक्ता सबान्धवाः धर्मार्थ काम मोक्षाणां त्वं च कारण रूपिणी श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं महालक्ष्मी नमो नमः। यथा माता स्तनन्तानां शिशूनां शैव शवे सदा तथा त्वं सर्वदा माता सर्वेषां सर्वरूपतः श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं महालक्ष्मी नमो नमः। मातृहीनस्तनत्यक्त्याज दैवज्जीवति देवतः त्वया हीनो न कोऽपी च जित्ते वेच निश्चितम् श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं महालक्ष्मी नमो नमः। सुप्रसन्ना स्वरूपात्वं मां प्रसन्ना भवाम्बिके वैरग्रस्तं च विषयं देहि मह्यं सनातनी श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं महालक्ष्मी नमो नमः। वयं यावत्त्वजाहीना बन्धुहीनाश्च भिक्षुकाः सर्वसम्पद्विनिनांश्च ताद्देवहरिप्रिये श्रीं ह्रीं ग्लीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं महालक्ष्मी नमो नमः। राज्यं देहि श्रियं देहि बलं देहि सुरेश्वरि कीर्तिं देहि धनं देहि यशो मह्यं च देवहि श्रीं ह्रीं ह्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं महालक्ष्मी नमो नमः। कामं देहि मतिं देहि भोगां देहि हरिप्रिये ज्ञानं देहि च धर्मं च सर्वशोभामेक्षदं श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं महालक्ष्मी नमो नमः। प्रभावं च प्रतापं च सर्वाधिकारमेव च जयपराक्रमं च युद्धे परमेश्वर्ययमेव च श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं महालक्ष्मी नमो नमः। इदं स्तोत्रं महापुण्यं त्रिसंध्यञ्च पठेन्नरः कुबेरतुल्य भवेत् राजराजेश्वरो महान्। श्रीं ह्रीं ह्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं महालक्ष्मी नमो नमः। सिद्धिस्तोत्रं यदि पठेत् सोऽपि कल्पतरुन्नरः पञ्चलक्षे जपेनैव स्तोत्रसिद्धिर्भवेन्द्रुणां। श्रीं ह्रीं ह्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं ह्रीं महालक्ष्मी नमो नमः। सिद्धिस्तोत्रं यथे पठेत् मासेकं च संयतः महासुखी च राजेन्द्रो भविष्यति न संशयः। श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं महालक्ष्मी नमो नमः। ॐ नमः इति श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ॐ महालक्ष्मी नमः। नमः कमलवासिन्ये नारायण्ये नमो नमः। कृष्णप्रियायै सारायै पद्मायै च नमो नमः। श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ॐ महालक्ष्मी नमः। पद्मपत्रे क्षयायै च पद्मास्यायै नमो नमः। पद्मासनायै पद्मिन्यै वैष्णव्यै च नमो नमः। श्रीं ह्रीं श्रीं
कमले कमलालये प्रसेद प्रसेद श्रीं ह्रीं श्रीं ॐ महालक्ष्मी नमः सर्वसंपत्स्वरूपाये सर्वद्राक्षये नमो नमः सुखदाये मोक्षदाये सिद्धिदाये नमो नमः श्रीं ह्रीं श्रीं कमले कमलालये प्रसेद प्रसेद श्रीं ह्रीं श्रीं ॐ महालक्ष्मी नमः हरिभक्ते प्रदात्रे च हर्षदात्रे नमो नमः कृष्णवक्षस्थिताये कृष्णाशये नमो नमः श्रीं ह्रीं श्रीं कमले कमलालये प्रसेद प्रसेद श्रीं ह्रीं श्रीं ॐ महालक्ष्मी नमः कृष्णशोभास्वरूपाये रत्नपद्मे च शोभने सम्पद्धिष्ठातृदेव्ये च महादेव्यै नमो नमः श्रीं ह्रीं श्रीं कमले कमलालये प्रसेद प्रसेद श्रीं ह्रीं श्रीं ॐ महालक्ष्मी नमः शस्याधिष्ठातृदेव्ये च शस्यायै च नमो नमः नमो बुद्धिस्वरूपाये बुद्धिदाये नमो नमः श्रीं ह्रीं श्रीं कमले कमलालये प्रसेद प्रसेद श्रीं ह्रीं श्रीं महालक्ष्मी नमः वैकुंठे च महालक्ष्मीर् लक्ष्मी क्षीरोदसागरे स्वर्गलक्ष्मी दृङ्गृहे च राजलक्ष्मीर्नृपालये श्रीं ह्रीं ह्रीं कमले कमलालये प्रसेद प्रसेद श्रीं ह्रीं ह्रीं ॐ महालक्ष्मी नमः गृहलक्ष्मीश्च गृहाणां गेहे च गृहदेवता सुरभिसां गवां माता दक्षिणा यज्ञकामिनी श्रीं ह्रीं ह्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं ह्रीं महालक्ष्मी नमो नमः अदितिर्देव माता त्वं कमला कमलालये स्वाहा तं च वीरदाने काव्यदाने स्वधा स्मृता श्रीं ह्रीं ह्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं ह्रीं महालक्ष्मी नमो नमः तवं हि विष्णुस्वरूपा च सर्वधारा वसुन्धरा शुद्धस्वरूपा स्वरूपा त्वं नारायणपरायणा श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं ह्रीं महालक्ष्मी नमो नमः क्रोधहिंसा वर्जिता च वरदा च शुभानना परमार्थप्रदात्वं च हरिदास्यप्रदा परा श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं महालक्ष्मी नमो नमः यथा विना जगत्सर्वं भस्मी भूतामसारकं जन्मृत्युं च विश्वं च शिवतुल्यं यथा विना श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं महालक्ष्मी नमो नमः सर्वेषां च परात्वं हि सर्वबान्धवजुरूपिणी यथा विना च सभ्याश्चो बान्धर्वे बान्धवः सदा श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं महालक्ष्मी नमो नमः त्वया हीनो बन्धुहीना त्वया युक्ता सबान्धवाः धर्मार्थकाममोक्षाणां त्वं च कारणरूपिणी श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं महालक्ष्मी नमो नमः यथा माता स्तनन्तानां शिशूनां शैव शवे सदा तथा त्वं सर्वदा माता सर्वेषां सर्वरूपतः श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं महालक्ष्मी नमो नमः मातृहीनस्तनत्यक्त्याज दैवज्जीवति देवतः त्वया हीनो न कोऽपि च जित्ते वैच निश्चितं श्रीं ह्रीं ह्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं महालक्ष्मी नमो नमः सुप्रसन्ना स्वरूपा त्वं मां प्रसन्ना भवाम्बिके वैरग्रस्तं च विषयं देहि मह्यं सनातनी श्रीं ह्रीं ह्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं ह्रीं महालक्ष्मी नमो नमः वयं यावत्त्वजाहीना बन्धुहीनाश्च भिक्षुकाः सर्वसम्पद्विनाश्च
तादेव हरिप्रिये श्रीं ह्रीं ग्लिं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं महालक्ष्मी नमो नमः। राज्यं देहे श्रियं देहे बलं देहे सुरेश्वरी कीर्तिं देहे धनं देहे यशो मह्यं च देवहि। श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं महालक्ष्मी नमो नमः। कामं देहे मतिं देहे भोगां देहे हरिप्रिये ज्ञानं देहे च धर्मं च सर्वसौभाग्यमेक्षदम्। श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं महालक्ष्मी नमो नमः। प्रभावं च प्रतापं च सर्वाधिकारमेव च जय पराक्रमं च युद्धे परमेश्वर्ययमेव च। श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं महालक्ष्मी नमो नमः। इदं स्तोत्रं महापुण्यं त्रिसंध्यञ्च पठेन्नरः कुबेरतुल्य भवेत् राजराजेश्वरो महान्। श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं महालक्ष्मी नमो नमः। सिद्धिस्तोत्रं यदि पठेत् सोपि कल्पतरुन्नरः पञ्चलक्षे जपेनैव स्तोत्रसिद्धिर्भवेन्द्रुणां। श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं महालक्ष्मी नमो नमः। सिद्धिस्तोत्रं यथे पठेत् मासेकं च संयतः महासुखी च राजेन्द्रो भविष्यति न संशयः। श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं महालक्ष्मी नमो नमः। ॐ नमः इति श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ॐ महालक्ष्मी नमः। नमः कमलवासिन्ये नारायण्ये नमो नमः। कृष्णप्रियाये साराये पद्माये च नमो नमः। श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ॐ महालक्ष्मी नमः। पद्मपत्रेक्षयाये च पद्मास्याये नमो नमः। पद्मासनाये पद्मिन्ये वैष्णव्ये च नमो नमः। श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ॐ महालक्ष्मी नमः। सर्वसंपत्स्वरूपाये सर्वद्राक्षये नमो नमः। सुखदाये मोक्षदाये सिद्धिदाये नमो नमः। श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ॐ महालक्ष्मी नमः। हरिभक्ते प्रदात्रे च हर्षदात्रे नमो नमः। कृष्णवक्षस्थिताये कृष्णाशये नमो नमः। श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ॐ महालक्ष्मी नमः। कृष्णशोभास्वरूपाये रत्नपद्मे च शोभने सम्पद्धिष्ठातृदेव्ये च महादेव्यै नमो नमः। श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ॐ महालक्ष्मी नमः। शस्याधिष्ठातृदेव्ये च शस्यायै च नमो नमः। नमो बुद्धिस्वरूपाये बुद्धिदाये नमो नमः। श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं महालक्ष्मी नमः। वैकुण्ठे च महालक्ष्मीर्लक्ष्मी क्षीरोदसागरे स्वर्गलक्ष्मी दृङ्गृहे च राजलक्ष्मीर्नृपालये। श्रीं ह्रीं ह्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं ह्रीं ॐ महालक्ष्मी नमः। गृहलक्ष्मीश्च गृहाणां गेहे च गृहदेवता सुरभिसां गवां माता दक्षिणायज्ञकामिनी। श्रीं ह्रीं ह्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं ह्रीं महालक्ष्मी नमो नमः। अदितिर्देव माता त्वं कमला कमलालये स्वाहा तं च वीरदाने काव्यदाने स्वधा स्मृता।
श्रीं ह्रीं ह्लीं कमले कमलालये प्रसीद प्रसीद। श्रीं ह्रीं ह्रीं महालक्ष्मी नमो नमः। तवं हि विष्णुस्वरूपा च सर्वधारा वसुंधरा शुद्धस्वरूपा स्वरूपा त्वं नारायणपरायणा। श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद। श्रीं ह्रीं ह्रीं महालक्ष्मी नमो नमः। क्रोधहिंसा वर्जिता च वरदा च शुभानना परमार्थप्रदात्वं च हरिदास्यप्रदा परा। श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद। श्रीं ह्रीं श्रीं महालक्ष्मी नमो नमः। यथा विना जगत्सर्वं भस्मी भूतामसारकं जन्मृत्युं च विश्वं च शिवतुल्यं यथा विना। श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद। श्रीं ह्रीं श्रीं महालक्ष्मी नमो नमः। सर्वेषां च परात्वं हि सर्वबान्धवजुरूपिणी यथा विना च सभ्याश्यो बान्धर्वे बान्धवः सदा। श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद। श्रीं ह्रीं श्रीं महालक्ष्मी नमो नमः। त्वया हीनो बन्धुहीना स्वया युक्ता सबान्धवाः धर्मार्थकाममोक्षाणां त्वं च कारणरूपिणी। श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद। श्रीं ह्रीं श्रीं महालक्ष्मी नमो नमः। यथा माता स्तनन्तानां शिशूनां शैव शवे सदा तथा त्वं सर्वदा माता सर्वेषां सर्वरूपतः। श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद। श्रीं ह्रीं श्रीं महालक्ष्मी नमो नमः। मातृहीनस्तनत्यक्त्याज दैवज्जीवति देवतः त्वया हीनो न कोऽपि च जित्ते वैच निश्चितम्। श्रीं ह्रीं ह्रीं कमले कमलालये प्रसीद प्रसीद। श्रीं ह्रीं श्रीं महालक्ष्मी नमो नमः। सुप्रसन्ना स्वरूपा त्वं मां प्रसन्ना भवाम्बिके। वैरग्रस्तं च विषयं देहि मह्यं सनातनी। श्रीं ह्रीं ह्रीं कमले कमलालये प्रसीद प्रसीद। श्रीं ह्रीं ह्रीं महालक्ष्मी नमो नमः। वयं यावत्त्वयाहीना बन्धुहीनाश्च भिक्षुकाः सर्वसम्पद्विनाश्च ताद्देव हरिप्रिये। श्रीं ह्रीं ह्लीं कमले कमलालये प्रसीद प्रसीद। श्रीं ह्रीं श्रीं महालक्ष्मी नमो नमः। राज्यं देहे श्रियं देहे बलं देहे सुरेश्वरी कीर्तिं देहे धनं देहे यशो मह्यं च देवहि। श्रीं ह्रीं ह्रीं कमले कमलालये प्रसीद प्रसीद। श्रीं ह्रीं श्रीं महालक्ष्मी नमो नमः। कामं देहि मतिं देहि भोगां देहि हरिप्रिये ज्ञानं देहि च धर्मं च सर्वसौभाग्यमेक्षदम्। श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद। श्रीं ह्रीं श्रीं महालक्ष्मी नमो नमः। प्रभावं च प्रतापं च सर्वाधिकारमेव च जयपराक्रमं च युद्धे परमेश्वर्ययमेव च। श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद। श्रीं ह्रीं श्रीं महालक्ष्मी नमो नमः। इदं स्तोत्रं महापुण्यं त्रिसंध्यं पठेन्नरः कुबेरतुल्य भवेत् राजराजेश्वरो महान्। श्रीं ह्रीं ह्रीं कमले कमलालये प्रसीद प्रसीद। श्रीं ह्रीं श्रीं महालक्ष्मी नमो नमः। सिद्धिस्तोत्रं यदि पठेत् सोऽपि कल्पतरुन्नरः पञ्चलक्षे जपेनैव स्तोत्रसिद्धिर्भवेन्द्रुणां। श्रीं ह्रीं ह्रीं कमले कमलालये प्रसीद प्रसीद। श्रीं ह्रीं ह्रीं महालक्ष्मी नमो नमः। सिद्धिस्तोत्रं यथे पठेत् मासेकं च संयतः महासुखी च राजेन्द्रो भविष्यति न संशयः। श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद। श्रीं ह्रीं श्रीं महालक्ष्मी नमो नमः। ॐ नमः इति श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद। श्रीं ह्रीं श्रीं
ॐ महालक्ष्म्यै नमः। नमः कमलवासिन्यै नारायण्यै नमो नमः। कृष्णप्रियायै सारायै पद्मायै च नमो नमः। श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद। श्रीं ह्रीं श्रीं ॐ महालक्ष्म्यै नमः। पद्मपत्रे क्षयायै च पद्मास्यायै नमो नमः। पद्मासनायै पद्मिन्यै वैष्णव्यै च नमो नमः। श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद। श्रीं ह्रीं श्रीं ॐ महालक्ष्म्यै नमः। सर्वसम्पत्स्वरूपायै सर्वद्राक्षै नमो नमः। सुखदायै मोक्षदायै सिद्धिदायै नमो नमः। श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद। श्रीं ह्रीं श्रीं ॐ महालक्ष्म्यै नमः। हरिभक्ति प्रदात्रे च हर्षदात्रे नमो नमः। कृष्णवक्षस्थितायै कृष्णाशयै नमो नमः। श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद। श्रीं ह्रीं श्रीं ॐ महालक्ष्म्यै नमः। कृष्णशोभास्वरूपायै रत्नपद्मे च शोभने सम्पद्धिष्ठातृदेव्यै च महादेव्यै नमो नमः। श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद। श्रीं ह्रीं श्रीं ॐ महालक्ष्म्यै नमः। शस्याधिष्ठातृदेव्यै च शस्यायै च नमो नमः। नमो बुद्धिस्वरूपायै बुद्धिदायै नमो नमः। श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद। श्रीं ह्रीं श्रीं महालक्ष्म्यै नमः। वैकुण्ठे च महालक्ष्मीर्लक्ष्मी क्षीरोदसागरे स्वर्गलक्ष्मी दृङ्गृहे च राजलक्ष्मीर्नृपालये। श्रीं ह्रीं ह्रीं कमले कमलालये प्रसीद प्रसीद। श्रीं ह्रीं ह्रीं ॐ महालक्ष्म्यै नमः। गृहलक्ष्मीश्च गृहाणां गेहे च गृहदेवता सुरभिसां गवां माता दक्षिणायज्ञकामिनी। श्रीं ह्रीं ह्रीं कमले कमलालये प्रसीद प्रसीद। श्रीं ह्रीं ह्रीं महालक्ष्म्यै नमो नमः। अदितिर्देव माता त्वं कमला कमलालये स्वाहा तं च हविर्दाने काव्यदाने स्वधा स्मृता। श्रीं ह्रीं ह्रीं कमले कमलालये प्रसीद प्रसीद। श्रीं ह्रीं ह्रीं महालक्ष्म्यै नमो नमः। त्वं हि विष्णुस्वरूपा च सर्वधारा वसुन्धरा शुद्धस्वरूपा स्वरूपा त्वं नारायणपरायणा। श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद। श्रीं ह्रीं ह्रीं महालक्ष्म्यै नमो नमः। क्रोधहिंसा वर्जिता च वरदा च शुभानना परमार्थप्रदात्वं च हरिदास्यप्रदा परा। श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद। श्रीं ह्रीं श्रीं महालक्ष्म्यै नमो नमः। यथा विना जगत्सर्वं भस्मी भूतामसारकं जन्मृत्युं च विश्वं च शिवतुल्यं यथा विना। श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद। श्रीं ह्रीं श्रीं महालक्ष्म्यै नमो नमः। सर्वेषां च परात्वं हि सर्वबान्धवसुरूपिणी यथा विना च सभ्याश्चो बान्धर्वे बान्धवः सदा। श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद। श्रीं ह्रीं श्रीं महालक्ष्म्यै नमो नमः। त्वया हीनो बन्धुहीना स्वया युक्ता सबान्धवाः धर्मार्थकाममोक्षाणां त्वं च कारणरूपिणी। श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद। श्रीं ह्रीं श्रीं महालक्ष्म्यै नमो नमः। यथा माता स्तनन्तानां शिशूनां शैव शवे सदा तथा त्वं सर्वदा माता सर्वेषां सर्वरूपतः। श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद। श्रीं ह्रीं श्रीं महालक्ष्म्यै नमो नमः। मातृहीनस्तनत्यक्त्याज दैवज्जीवति देवतः त्वया हीनो न कोऽपि च
जित्ते वेच निश्चितम् श्रीं ह्रीं ह्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं महालक्ष्मी नमो नमः। सुप्रसन्ना स्वरूपात्वं मां प्रसन्ना भवाम्बिके। वैरग्रस्तं च विषयं देहि मह्यं सनातनी। श्रीं ह्रीं ह्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं ह्रीं महालक्ष्मी नमो नमः। वयं यावत्त्वजाहीना बन्धुहीनाश्च भिक्षुकाः सर्वसम्पद्विनिनांश्च ताद्देवहरिप्रिये। श्रीं ह्रीं ह्लीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं ह्रीं महालक्ष्मी नमो नमः। राज्यं देहि श्रियं देहि बलं देहि सुरेश्वरी कीर्तिं देहि धनं देहि यशो मह्यं च देवहि। श्रीं ह्रीं ह्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं ह्रीं महालक्ष्मी नमो नमः। कामं देहि मतिं देहि भोगां देहि हरिप्रिये ज्ञानं देहि च धर्मं च सर्वशोभामेक्षदम्। श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं महालक्ष्मी नमो नमः। प्रभावं च प्रतापं च सर्वाधिकारमेव च जयपराक्रमं च युद्धे परमेश्वर्ययमेव च। श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं महालक्ष्मी नमो नमः। इदं स्तोत्रं महापुण्यं त्रिसंध्यञ्च पठेन्नरः कुबेरतुल्य भवेत् राजराजेश्वरो महान्। श्रीं ह्रीं ह्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं महालक्ष्मी नमो नमः। सिद्धिस्तोत्रं यदि पठेत् सोऽपि कल्पतरुन्नरः पञ्चलक्षेजपेनैव स्तोत्रसिद्धिर्भवेन्द्रुणां। श्रीं ह्रीं ह्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं ह्रीं महालक्ष्मी नमो नमः। सिद्धिस्तोत्रं यथे पठेत् मासेकं च संयतः महासुखी च राजेन्द्रो भविष्यति न संशयः। श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं महालक्ष्मी नमो नमः। ॐ नमः इति श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ॐ महालक्ष्मी नमः। नमः कमलवासिन्ये नारायण्ये नमो नमः। कृष्णप्रियायै सारायै पद्मायै च नमो नमः। श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ॐ महालक्ष्मी नमः। पद्मपत्रेक्षयायै च पद्मास्यायै नमो नमः। पद्मासनायै पद्मिन्यै वैष्णव्यै च नमो नमः। श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ॐ महालक्ष्मी नमः। सर्वसम्पत्स्वरूपायै सर्वद्राक्षै नमो नमः। सुखदायै मोक्षदायै सिद्धिदायै नमो नमः। श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ॐ महालक्ष्मी नमः। हरिभक्ति प्रदात्रे च हर्षदात्रे नमो नमः। कृष्णवक्षस्थितायै कृष्णाशये नमो नमः। श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ॐ महालक्ष्मी नमः। कृष्णशोभास्वरूपायै रत्नपद्मे च शोभने सम्पद्धिष्ठातृदेव्यै च महादेव्यै नमो नमः। श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ॐ महालक्ष्मी नमः। शस्याधिष्ठातृदेव्यै च शस्यायै च नमो नमः। नमो बुद्धिस्वरूपायै बुद्धिदायै नमो नमः। श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं महालक्ष्मी नमः। वैकुण्ठे च महालक्ष्मीर्लक्ष्मी क्षीरोदसागरे स्वर्गलक्ष्मी दृङ्गृहे च राजलक्ष्मीर्नृपालये। श्रीं ह्रीं ह्रीं
कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं ह्रीं ॐ महालक्ष्मी नमः। गृहलक्ष्मीश्च गृहाणां गेहे च गृहदेवता सुरभिसां गवां माता दक्षिणा यज्ञकामिनी श्रीं ह्रीं ह्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं ह्रीं महालक्ष्मी नमो नमः। अदितिर्देव माता त्वं कमला कमलालये स्वाहा तं च वीरदाने काव्यदाने स्वधा स्मृता श्रीं ह्रीं ह्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं ह्रीं महालक्ष्मी नमो नमः। तवं हि विष्णुस्वरूपा च सर्वधारा वसुंधरा शुद्धस्वरूपा स्वरूपा त्वं नारायण परायणा श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं ह्रीं महालक्ष्मी नमो नमः। क्रोधहिंसा वर्जिता च वरदा च शुभानना परमार्थप्रदा त्वं च हरिदास्यप्रदा परा श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं महालक्ष्मी नमो नमः। यथा विना जगत् सर्वं भस्मी भूतामसारकं जन्मृत्युं च विश्वं च शिवतुल्यं यथा विना श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं महालक्ष्मी नमो नमः। सर्वेषां च परात्वं हि सर्वबान्धवजुरूपिणी यथा विना च सभ्याश्यो बान्धर्वे बान्धवः सदा श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं महालक्ष्मी नमो नमः। त्वया हीनो बन्धुहीना स्वया युक्ता सबान्धवाः धर्मार्थकाममोक्षाणां त्वं च कारणरूपिणी श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं महालक्ष्मी नमो नमः। यथा माता स्तनन्तानां शिशूनां शैव शवे सदा तथा त्वं सर्वदा माता सर्वेषां सर्वरूपतः श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं महालक्ष्मी नमो नमः। मातृहीनस्तनत्यक्त्याज दैवज्जीवति देवतः त्वया हीनो न कोऽपी च जित्ते वैच निश्चितं श्रीं ह्रीं ह्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं महालक्ष्मी नमो नमः। सुप्रसन्ना स्वरूपा त्वं मां प्रसन्ना भवाम्बिके वैरग्रस्तं च विषयं देहि मह्यं सनातनी श्रीं ह्रीं ह्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं ह्रीं महालक्ष्मी नमो नमः। वयं यावत्त्वजाहीना बन्धुहीनाश्च भिक्षुकाः सर्वसम्पद्विनाश्च ताद्देवहरिप्रिये श्रीं ह्रीं ह्लीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं ह्रीं महालक्ष्मी नमो नमः। राज्यं देहे श्रियं देहे बलं देहे सुरेश्वरे कीर्तिं देहे धनं देहे यशो मह्यं च देवहि श्रीं ह्रीं ह्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं ह्रीं महालक्ष्मी नमो नमः। कामं देहे मतिं देहे भोगां देहे हरिप्रिये ज्ञानं देहे च धर्मं च सर्वसौभाग्यमेक्षदं श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं महालक्ष्मी नमो नमः। प्रभावं च प्रतापं च सर्वाधिकारमेव च जयपराक्रमं च युद्धे परमेश्वर्ययमेव च श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं महालक्ष्मी नमो नमः। इदं स्तोत्रं महापुण्यं त्रिसंध्यञ्च पठेन्नरः कुबेरतुल्य भवेत् राजराजेश्वरो महान् श्रीं ह्रीं ह्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं ह्रीं महालक्ष्मी नमो नमः। सिद्धिस्तोत्रं यदि पठेत् सोऽपि कल्पतरुन्नरः पञ्चलक्षे जपेनैव स्तोत्रसिद्धिर्भवेन्द्रुणां
श्रीं ह्रीं ह्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं ह्रीं महालक्ष्मी नमो नमः। सिद्धिस्तोत्रं यथे पठेत् मासेकं च संयतः महासुखी च राजेन्द्रो भविष्यति न संशयः। श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं महालक्ष्मी नमो नमः। ॐ नमः इति श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ॐ महालक्ष्मी नमः। नमः कमलवासिन्ये नारायण्ये नमो नमः। कृष्णप्रियाये साराये पद्माये च नमो नमः। श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ॐ महालक्ष्मी नमः। पद्मपत्रेक्षयाये च पद्मास्याये नमो नमः। पद्मासनाये पद्मिन्ये वैष्णव्ये च नमो नमः। श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ॐ महालक्ष्मी नमः। सर्वसंपत्स्वरूपाये सर्वद्राक्षये नमो नमः। सुखदाये मोक्षदाये सिद्धिदाये नमो नमः। श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ॐ महालक्ष्मी नमः। हरिभक्ति प्रदात्रे च हर्षदात्रे नमो नमः। कृष्णवक्षस्थिताये कृष्णाशये नमो नमः। श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ॐ महालक्ष्मी नमः। कृष्णशोभास्वरूपाये रत्नपद्मे च शोभने सम्पद्धिष्ठातृदेव्ये च महादेव्यै नमो नमः। श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ॐ महालक्ष्मी नमः। शस्याधिष्ठातृदेव्ये च शस्यायै च नमो नमः। नमो बुद्धिस्वरूपाये बुद्धिदाये नमो नमः। श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं महालक्ष्मी नमः। वैकुण्ठे च महालक्ष्मीर् लक्ष्मी क्षीरोदसागरे स्वर्गलक्ष्मी दृङ्गृहे च राजलक्ष्मीर्नृपालये। श्रीं ह्रीं ह्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं ह्रीं ॐ महालक्ष्मी नमः। गृहलक्ष्मीश्च गृहाणां गेहे च गृहदेवता सुरभिसां गवा माता दक्षिणायज्ञकामिनी। श्रीं ह्रीं ह्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं ह्रीं महालक्ष्मी नमो नमः। अदितिर्देव मातात्वं कमला कमलालये स्वाहातं च वीरदाने काव्यदाने स्वधा स्मृता। श्रीं ह्रीं ह्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं ह्रीं महालक्ष्मी नमो नमः। तवं हि विष्णुस्वरूपा च सर्वधारा वसुन्धरा शुद्धस्वरूपा स्वरूपात्वं नारायणपरायणा। श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं ह्रीं महालक्ष्मी नमो नमः। क्रोधहिंसा वर्जिता च वरदा च शुभानना परमार्थप्रदात्वं च हरिदास्यप्रदा परा। श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं महालक्ष्मी नमो नमः। यथा विना जगत्सर्वं भस्मी भूतामसारकं जन्मृत्युं च विश्वं च शिवतुल्यं यथा विना। श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं महालक्ष्मी नमो नमः। सर्वेषां च परात्वं हि सर्वबान्धवजुरूपिणी यथा विना च सभ्याश्यो बान्धर्वे बान्धवः सदा। श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं महालक्ष्मी नमो नमः। त्वया हीनो बन्धुहीना स्वया युक्ता सबान्धवाः
धर्मार्थ काम मोक्षाणाम तवम च कारण रूपिणी श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं महालक्ष्मी नमो नमः। यथा माता स्तनन्तानां शिशूनां शैव शवे सदा तथा त्वं सर्वदा माता सर्वेषां सर्वरूपतः। श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं महालक्ष्मी नमो नमः। मातृहीनस्तनत्यक्त्याज दैवज्जीवति देवतः त्वयाहिनो नः कोऽपीज जित्ते वैचनिश्चितम्। श्रीं ह्रीं ह्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं महालक्ष्मी नमो नमः। सुप्रसन्ना स्वरूपात्वं मां प्रसन्ना भवाम्बिके वैरग्रस्तं च विषयं देहि मह्यं सनातनी। श्रीं ह्रीं ह्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं ह्रीं महालक्ष्मी नमो नमः। वयं यावत्त्वयाहीना बन्धुहीनाश्च भिक्षुकाः सर्वसम्पद्विनिनांश्च ताद्देवहरिप्रिये। श्रीं ह्रीं ह्लीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं ह्रीं महालक्ष्मी नमो नमः। राज्यं देहि श्रियं देहि बलं देहि सुरेश्वरी कीर्तिं देहि धनं देहि यशो मह्यं च देवहि। श्रीं ह्रीं ह्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं ह्रीं महालक्ष्मी नमो नमः। कामं देहि मतिं देहि भोगां देहि हरिप्रिये ज्ञानं देहि च धर्मं च सर्वसौभाग्यमेक्षदम्। श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं महालक्ष्मी नमो नमः। प्रभावं च प्रतापं च सर्वाधिकारमेव च जयपराक्रमं च युद्धे परमेश्वर्ययमेव च। श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं महालक्ष्मी नमो नमः। इदं स्तोत्रं महापुण्यं त्रिसंध्यञ्च पठेन्नरः कुबेरतुल्य भवेत् राजराजेश्वरो महान्। श्रीं ह्रीं ह्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं महालक्ष्मी नमो नमः। सिद्धिस्तोत्रं यदि पठेत् सोऽपि कल्पतरुन्नरः पञ्चलक्षे जपेनैव स्तोत्रसिद्धिर्भवेन्द्रुणां। श्रीं ह्रीं ह्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं ह्रीं महालक्ष्मी नमो नमः। सिद्धिस्तोत्रं यथे पठेत् मासेकं च संयतः महासुखी च राजेन्द्रो भविष्यति न संशयः। श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं महालक्ष्मी नमो नमः। ॐ नमः इति श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ॐ महालक्ष्मी नमः। नमः कमलवासिन्ये नारायण्ये नमो नमः। कृष्णप्रियाये साराये पद्माये च नमो नमः। श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ॐ महालक्ष्मी नमः। पद्मपत्रे क्षयाये च पद्मास्याये नमो नमः। पद्मासनाये पद्मिन्ये वैष्णव्ये च नमो नमः। श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ॐ महालक्ष्मी नमः। सर्वसम्पत्स्वरूपाये सर्वद्राक्षये नमो नमः। सुखदाये मोक्षदाये सिद्धिदाये नमो नमः। श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ॐ महालक्ष्मी नमः। हरिभक्ते प्रदात्रे च हर्षदात्रे नमो नमः। कृष्णवक्षस्थिताये कृष्णाशये नमो नमः। श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ॐ महालक्ष्मी नमः। कृष्णशोभास्वरूपाये रत्नपद्मे च शोभने सम्पद्धिष्ठातृदेव्ये च महादेव्यै नमो नमः।
श्रीं ह्रीं ह्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं ह्रीं ॐ महालक्ष्मी नमः। शस्याधिष्ठातृदेव्यै च शस्यायै च नमो नमः। नमो बुद्धिस्वरूपायै बुद्धिदायै नमो नमः। श्रीं ह्रीं ह्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं ह्रीं महालक्ष्मी नमः। वैकुंठे च महालक्ष्मीर् लक्ष्मी क्षीरोदसागरे स्वर्गलक्ष्मी दृङ्गृहे च राजलक्ष्मीर्नृपालये श्रीं ह्रीं ह्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं ह्रीं ॐ महालक्ष्मी नमः। गृहलक्ष्मीश्च गृहाणां गेहे च गृहदेवता सुरभिसां गवा माता दक्षिणायज्ञकामिनी श्रीं ह्रीं ह्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं ह्रीं महालक्ष्मी नमो नमः। अदितिर्देव माता त्वं कमला कमलालये स्वाहा तं च वीरदाने काव्यदाने स्वधा स्मृता श्रीं ह्रीं ह्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं ह्रीं महालक्ष्मी नमो नमः। तवं हि विष्णुस्वरूपा च सर्वधारा वसुन्धरा शुद्धस्वरूपा स्वरूपा त्वं नारायणपरायणा श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं ह्रीं महालक्ष्मी नमो नमः। क्रोधहिंसा वर्जिता च वरदा च शुभानना परमार्थप्रदा त्वं च हरिदास्यप्रदा परा श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं महालक्ष्मी नमो नमः। यथा विना जगत्सर्वं भस्मी भूतामसारकं जन्मृत्युं च विश्वं च शिवतुल्यं यथा विना श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं महालक्ष्मी नमो नमः। सर्वेषां च परात्वं हि सर्वबान्धवजुरूपिणी यथा विना च सभ्याश्चो बान्धर्वे बान्धवः सदा श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं महालक्ष्मी नमो नमः। त्वया हीनो बन्धुहीना त्वया युक्ता सबान्धवाः धर्मार्थकाममोक्षाणां त्वं च कारणरूपिणी श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं महालक्ष्मी नमो नमः। यथा माता स्तनन्तानां शिशूनां शैव शवे सदा तथा त्वं सर्वदा माता सर्वेषां सर्वरूपतः श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं महालक्ष्मी नमो नमः। मातृहीनस्तनत्यक्त्याज दैवज्जीवति देवतः त्वया हीनो न कोऽपी च जित्ते वेच निश्चितं श्रीं ह्रीं ह्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं महालक्ष्मी नमो नमः। सुप्रसन्ना स्वरूपा त्वं मां प्रसन्ना भवाम्बिके वैरग्रस्तं च विषयं देहि मह्यं सनातनी श्रीं ह्रीं ह्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं ह्रीं महालक्ष्मी नमो नमः। वयं यावत्त्वया हीना बन्धुहीनाश्च भिक्षुकाः सर्वसम्पद्विनांश्च तद्देव हरिप्रिये श्रीं ह्रीं ह्लीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं ह्रीं महालक्ष्मी नमो नमः। राज्यं देहे श्रियं देहे बलं देहे सुरेश्वरे कीर्तिं देहे धनं देहे यशो मह्यं च देवहि श्रीं ह्रीं ह्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं ह्रीं महालक्ष्मी नमो नमः। कामं देहि मतिं देहि भोगां देहि हरिप्रिये ज्ञानं देहि च धर्मं च सर्वशोभामेक्षदं श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं महालक्ष्मी नमो नमः। प्रभावं च प्रतापं च सर्वाधिकारमेव च जयपराक्रमं च युद्धे परमेश्वर्यजमेव च श्रीं ह्रीं श्रीं कमले कमलालये
प्रसीद प्रसीद श्री ह्रीं श्रीं महालक्ष्मे नमो नमः। इदं स्तोत्रं महापुण्यं त्रिसंध्यं पठेन्नरः कुबेरतुल्य भवेत् राजराजेश्वरो महान्। श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं महालक्ष्मे नमो नमः। सिद्धिस्तोत्रं यदि पठेत् सोपि कल्पतरुन्नरः पञ्चलक्षे जपे नैव स्तोत्रसिद्धिर्भवेन्द्रुणां। श्रीं ह्रीं ह्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं ह्रीं महालक्ष्मे नमो नमः। सिद्धिस्तोत्रं यथे पठेत् मासे कंच संयतः महासुखी च राजेन्द्रो भविष्यति न संशयः। श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं महालक्ष्मे नमो नमः। ॐ नमः इति।